विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये। शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रपद्ये। यदा वर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति कश्याम् तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 भजेऽहम्। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम्। क्वणत्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्चञ्जरी मञ्जरीलोलमालं लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटीररत्न स्फुरत्कान्तिनीराजनाराधिताङ्घ्रिं पुरः प्राञ्जलिन् आञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यं न मन्ये न मन्ये न मन्ये। यदा मत्समीपं कृतान्तः समेत्य प्रचण्डप्रकोभैर्भटैर्भीषयेन्मां तदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणं निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र। स सौमित्रिणा कैकेयी नन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान स्वभक्ताग्रगण्यैः कपीशैर्महिषैः अनीकैरनेकैश्च राम प्रसीद। नमस्ते नमोऽस्वीश राम प्रसीद प्रसाधि प्रसाधि प्रकाशं प्रभो मां। त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये। यतो भूदमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं। नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं। नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं। नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय। नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे। नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे। नमस्ते नमस्ते समस्त प्रपंच प्रभोग प्रयोग प्रमाण प्रवीण। मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै। शिलापित्वदङ्घ्रिक्षमासङ्गिरेणु प्रसादाद्धि चैतन्यमाधत्त राम। नरस्त्वत्पदद्वन्द्वसेवाधिदानात् सुचैतन्यमेतेति किं चित्रमत्र। पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र। भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त तोन्ते। स पुण्यः स गण्यः शरण्यो ममायं नरो वेदयो देवचूडामणिं त्वाम्। सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम। प्रचण्ड प्रताप प्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र। बलं ते कथं वर्ण्यतेऽतीव बाल्ये यथोखण्डिचण्डीश कोदण्डदण्डम्। दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थ गणेशम्। भवन्तं विना रामवीरो नरो वा सुरो वा मरो वा जयेत्कस्त्रिलोक्याम्। सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दम्। पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तम्। सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दम्। पिबन्नन्वहं नन्वहं नैव मृत्यो बिभेमि प्रसादादसादात्तवैव। असीता समेतैरकोदण्डभूषैः असौमित्रिवन्द्यैरचण्डप्रतापैः अलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलं दैवतैर्नः। अवीरासनस्थैरचिन्मुद्रिकाठ्यैरभक्त्याञ्जनेयादितत्त्वप्रकाशैः अमन्दारमूलैरमन्दारमालैररामाभिधेयैरलं दैवतैर्नः। असिन्धुप्रकोपैरवन्द्यप्रतापैरबन्धुप्रयाणैरमन्दस्मिताट्यैः अदण्डप्रवासैरखण्डप्रबोधैररामाभिधेयैरलं दैवतैर्नः। हरे राम सीतापथे रावणारे खरारे मुरारे सुरारे परेति। लपन्तं नयन्तं सदा कालमेवं समालोकयालोकया शेषबन्धो। नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी नन्दनेड्य। नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र। प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल। प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र। भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यम्। पठन् सन्ततं चिन्तयन् स्वान्तरङ्गे स एव स्वयं रामचन्द्रस्य धन्यः। शुभम्।